ॐ अस्य श्री विष्णु पंजर स्तोत्र महामंत्रस्य नारद ऋषिः अनुष्टुप् छन्दः श्री विष्णुः परमात्मा देवता अहम् बीजं सोहम् शक्तिः ॐ ग्रीं कीलकम् मम सर्वदेह रक्षणार्थम् जपे विनियोगः नारद ऋषये नमः मुखे श्री विष्णु परमात्मदेवतायै नमः हृदये अहं बीजं गुह्ये सोहं शक्तिः पादयोः ॐ ह्रीं कीलकं पादाग्रे ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः इति मन्त्रः ॐ ह्रां अङ्गुष्ठाभ्यां नमः ॐ ह्रीं तर्जनीभ्यां नमः ॐ ह्रूं मध्यमाभ्यां नमः ॐ ह्रैं मनामिकाभ्यां नमः ॐ ह्रौं कनिष्ठिकाभ्यां नमः ॐ ह्रः करतलकरपृष्ठाभ्यां नमः इति करन्यासः ॐ ह्रां हृदयाय नमः ॐ ह्रीं सरसे स्वाहा ॐ ह्रूं शिखायै वसत् ॐ ह्रैं कवचाय हुम् ॐ ह्रौं नेत्रत्रयाय औषत् ॐ ह्रः अस्त्राय पट् इति अङ्गन्यासः अहं बीजं प्राणायामं मन्त्रत्रयेण कुर्यात् परं परस्मात् प्रकृतेरनादमेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनम् त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरु मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ कौशभो रक्षे वैकुण्ठः सर्वदूषितम् नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षे वैकुण्ठः सर्वतो दिशम्
श्रीवस्त्रांकश्च सर्वक्षेमांगानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां त्रिधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवो वधु पुरुषोत्तमो वारुण्यां वायव्यां जयनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जर विष्णोऽहं विचरामि महीतले राजद्वारे पथि घोरे संग्रामे शत्रुसङ्कटे नदीषु चरणे चैव शोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराः स्थले रक्षतु वामनः हतव्यां नारसिंहाच्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः बन्धानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः श्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पटे नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्या मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्धसंपदा यस्त्विदं पते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् इति श्री ब्रह्माण्डपुराणे इन्द्रनारदसंवादे श्रीविष्णुपञ्जरस्तोत्रं सम्पूर्णम्।